ध्यानम्। त्रिनेत्रं गजास्यं चतुर्बाहुधारं परश्वादिशस्त्रैर्युतं भालचन्द्रं नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशम्। बिन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः देहांश्चतुर्विधांस्तत्त्वां स्तत्त्वाधार सनातनः। देहमोहयुतं ह्येकदन्त सोऽहं स्वरूपधृक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः। महोदरस्तथा देवो नानाबोधान् प्रतापवान् सदा रक्षतु मे बोधानन्दसंस्थो ह्यहर्निशम्। साङ्ख्यान् रक्षतु साङ्ख्येषु गजाननसुसिद्ध्यदः असत्येषु स्थितं मां स लम्बोदरश्च रक्षतु। सत्सु स्थितं सुमोहेन विकटो मां परात्परः रक्षतु भक्तवात्सल्यात् सदैकामृतधारक। आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः विघ्नराजो महाविघ्नैर्नानाखेरकरप्रभुः। अव्यक्तेषु स्थितं नित्यं धूम्रवर्णस्वरूपधृक् मां रक्षतु सुखाकार सहजः सर्वपूजितः। स्वसंवेदेषु संस्थं मां गणेशः स्वस्वरूपधृक् रक्षतु योगभावेन संस्थितो भवनायकः। अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः निवृत्तिरूपधृक् साक्षात् समाधिः सुखे रतः। योगशान्तिधरो मां तु रक्षतु योगसंस्थितं गणाधीशप्रसन्नात्मा सिद्धिबुद्धिः समन्वितः। पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः वाहन्यां याम्यं च नैऋत्यां चिन्तामणिर्वरप्रदः। रक्षतु पश्चिमे ढुण्ढुर्हेरम्बो वायुदिक्स्थितं विनायकश्चोत्तरे तु प्रमोदश्चेष दिक्स्थितम्। ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोधस्थितं सदा सर्वाङ्गेषु मयूरेश पातु मां भक्तिलालसः। यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः पुरशुपाशसंयुक्तो वरदाभयधारकः। इदं गणपते प्रोक्तं वज्रपञ्जरकं परम् धारयस्व महादेव विजयी त्वं भविष्यसि। यैदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजम्। यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात् वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः। त्रिकालं यः पठेत् नित्यं स गणेश इवापरः निर्विघ्न सर्वकार्येषु ब्रह्मभूतो भवेन्नरः। यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवति गणपप्रियः। धनं धान्यं पशून् विद्यामायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्तम् ऐश्वर्यं पठनाल्लभेत्। न भयं तस्य वज्रातु चक्राचूलाद् भवेत् कदा। शङ्करादिर्महादेव पठनादस्य नित्यशः। यं यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतं। पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम्। लक्षावृत्तिभिरेवं स सिद्धपञ्जरको भवेत्। स्तम्भयेदपि सूर्यं तु ब्रह्माण्डं वशमानयेत्। एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम। शिवो देवादिभिर्युक्तो हर्षितः सम्भूवः। ध्यानम्। त्रिनेत्रं गजास्यं चतुर्बाहुधारं परश्वादिशस्त्रैर्युतं भालचन्द्रं नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशम्। बिन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः। देहांश्चतुर्विधांस्तत्त्वां स्तत्त्वाधारसनातनः। देहमोहयुतं ह्येकदन्त सोऽहं स्वरूपधृक्। देहिनं मां विशेषेण रक्षतु भ्रमनाशकः। महोदरस्तथा देवो नानाबोधान् प्रतापवान्। सदा रक्षतु मे बोधानन्दसंस्थो ह्यहर्निशम्। साङ्ख्यान् रक्षतु साङ्ख्येषु गजाननसुसिद्ध्यदः। असत्येषु स्थितं मां स लम्बोदरश्च रक्षतु। सत्सु स्थितं सुमोहेन विकटो मां परात्परः। रक्षतु भक्तवात्सल्यात् सदैकामृतधारक। आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः। विघ्नराजो महाविघ्नैर्नानाखेरकरप्रभुः। अव्यक्तेषु स्थितं नित्यं धूम्रवर्णस्वरूपधृक्। मां रक्षतु सुखाकार सहजः सर्वपूजितः। स्वसंवेदेषु संस्थं मां गणेशस्वस्वरूपधृक्। रक्षतु योगभावेन संस्थितो भवनायकः। अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः। निवृत्तिरूपधृक् साक्षात् समाधिः सुखे रतः। योगशान्तिधरो मां तु रक्षतु योगसंस्थितं। गणाधीशप्रसन्नात्मा सिद्धिबुद्धिः समन्वितः। पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः। वाहन्यां याम्यं च नैऋत्यां चिन्तामणिर्वरप्रदः। रक्षतु पश्चिमे ढुण्ढुर्हेरम्बो वायुदिक्स्थितं। विनायकश्चोत्तरे तु प्रमोदश्चेष दिक्स्थितम्। ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोधस्थितं सदा। सर्वाङ्गेषु मयूरेश पातु मां भक्तिलालसः। यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः। पुरशुपाशसंयुक्तो वरदाभयधारकः। इदं गणपति प्रोक्तं वज्रपञ्जरकं परम्। धारयस्व महादेव विजयी त्वं भविष्यसि। यैदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजम्। यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात्। वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः। त्रिकालं यः पठेत् नित्यं स गणेश इवापरः। निर्विघ्न सर्वकार्येषु ब्रह्मभूतो भवेन्नरः। यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवति गणपप्रियः। धनं धान्यं पशून् विद्यामायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्तम् ऐश्वर्यं पठनाल्लभेत्। न भयं तस्य वज्रातु चक्राचूलाद् भवेत् कदा। शङ्करादिर्महादेव पठनादस्य नित्यशः। यं यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतं। पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम्। लक्षावृत्तिभिरेवं स सिद्धपञ्जरको भवेत्। स्तम्भयेदपि सूर्यं तु ब्रह्माण्डं वशमानयेत्। एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम। शिवो देवादिभिर्युक्तो हर्षितः सम्भूवः। ध्यानम्। त्रिनेत्रं गजास्यं चतुर्बाहुधारं परश्वादिशस्त्रैर्युतं भालचन्द्रं नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशम्। बिन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः। देहांश्चतुर्विधांस्तत्त्वां स्तत्त्वाधारसनातनः। देहमोहयुतं ह्येकदन्त सोऽहं स्वरूपधृक्। देहिनं मां विशेषेण रक्षतु भ्रमनाशकः। महोदरस्तथा देवो नानाबोधान् प्रतापवान्। सदा रक्षतु मे बोधानन्दसंस्थो ह्यहर्निशम्। साङ्ख्यान् रक्षतु साङ्ख्येषु गजाननसुसिद्ध्यदः। असत्येषु स्थितं मां स लम्बोदरश्च रक्षतु। सत्सु स्थितं सुमोहेन विकटो मां परात्परः। रक्षतु भक्तवात्सल्यात् सदैकामृतधारक। आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः। विघ्नराजो महाविघ्नैर्नानाखेरकरप्रभुः। अव्यक्तेषु स्थितं नित्यं धूम्रवर्णस्वरूपधृक्। मां रक्षतु सुखाकार सहजः सर्वपूजितः। स्वसंवेदेषु संस्थं मां गणेशस्वस्वरूपधृक्। रक्षतु योगभावेन संस्थितो भवनायकः। अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः। निवृत्तिरूपधृक् साक्षात् समाधिः सुखे रतः। योगशान्तिधरो मां तु रक्षतु योगसंस्थितम्। गणाधीश प्रसन्नात्मा सिद्धिबुद्धिः समन्वितः। पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः। वाहन्यां याम्यं च नैऋत्यां चिन्तामणिर्वरप्रदः। रक्षतु पश्चिमे ढुण्ढुर्हेरम्बो वायुदिक्स्थितम्। विनायकश्चोत्तरे तु प्रमोदश्चेष दिक्स्थितम्। ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोधस्थितं सदा। सर्वाङ्गेषु मयूरेश पातु मां भक्तिलालसः। यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः। पुरुषपाशसंयुक्तो वरदाभयधारकः। इदं गणपते प्रोक्तं वज्रपञ्जरकं परम्। धारयस्व महादेव विजयी त्वं भविष्यसि। यैदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजम्। यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात्। वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः। त्रिकालं यः पठेत् नित्यं स गणेश इवापरः। निर्विघ्न सर्वकार्येषु ब्रह्मभूतो भवेन्नरः। यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवति गणपप्रियः। धनं धान्यं पशून् विद्यामायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्तम् ऐश्वर्यं पठनाल्लभेत्। न भयं तस्य वज्रातु चक्राचूलाद् भवेत् कदा। शङ्करादिर्महादेव पठनादस्य नित्यशः। यं यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतं। पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम्। लक्षावृत्तिभिरेवं स सिद्धपञ्जरको भवेत्। स्तम्भयेदपि सूर्यं तु ब्रह्माण्डं वशमानयेत्। एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम। शिवो देवादिभिर्युक्तो हर्षितः सम्भूवः। इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम त्रयोविंशोऽध्यायः।